श्रीनारायण हृदयस्तोत्रम्। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायणः नमोऽस्तु ते। नारायणः परं धाम ध्यानं नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तु ते। नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोऽस्तु ते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणाद्रिन्दो नारायण नमोऽस्तु ते। रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते। नारायण उपास्यस्य गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सेव्यो नारायणः शुद्धो नारायण नमोऽस्तु ते। नारायण त्वमेवासि दहराखे हृदि स्थितः प्रेरकः पेर्यमाणानां त्वया प्रेरितमानसः त्वद्वाक्या शिरसा गृहीत्वा जपामि जनपावनम्। नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी। त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय न मे तद्वन्यस्यास्त्रास्ति त्वदन्यं न हि दैवतम् त्वदन्यं न हि जानामि पालकं पुण्यवर्धनम्। यावत् सांसारिको भावो मनस्यो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो। पापिनामहमेवाज्ञो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रदे। त्वयाहं नैव सृष्टेश्च न स्यात् तत्त्वदयालुता आमयो वा न सृष्टेश्चे दोषधस्य वृथोदयः। पापसङ्घपरिश्रान्तः पापात्मा पापरूपघृत त्वदन्य कोऽत्र पापेभ्यस्तात्रास्ति जगति तले। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव सर्वं मम देव देव। प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यति चेत् तद्विना कृतं तत्सर्वनिष्फलं प्रोक्तं लक्ष्मीर्युध्यति सर्वदा। एतत् सङ्कलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेद्य सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयमादौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जाप्यं सङ्कलीकरणं भवेत्। एवं मध्ये द्विवारेण जपेत् सङ्कलितं तु तं लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं तत्त्वजापीदकं कुर्यात् तेतत् सङ्कलितं शुभम्। सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत्। इति गुह्यतमं स्तोत्रं प्राप्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधये सुधिः। यत्रैतत्पुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधिः। भृगुर्वारे च रात्रे च
पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायणः नमोऽस्तु ते। नारायणः परं धाम ध्यानं नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तु ते। नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोऽस्तु ते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणाद्रिन्दो नारायण नमोऽस्तु ते। रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते। नारायण उपासस्य गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सेव्यो नारायणः शुद्धो नारायण नमोऽस्तु ते। नारायण त्वमेवासि दहराखे हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वद्वाज्ञा शिरसा गृहीत्वा जपामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय न मे तद्वन्यस्यास्त्रास्ति त्वदन्यन्न हि दैवतं त्वदन्य न हि जानामि पालकं पुण्यवर्धनं यावत् सांसारिको भावो मनस्यो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो पापिनामहमेवाज्ञो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रदे त्वयाहं नैव सृष्टेश्च न स्यात् तत्त्वदयालुता आमयो वा न सृष्टेश्चे दोषधस्य वृथोदयः पापसङ्घपरिश्रान्तः पापात्मा पापरूपघृत त्वदन्यकोऽत्र पापेभ्यस्तात्रास्ति जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव त्वमेव सर्वं मम देव प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यति चेत् तद्विना तत्सर्वनिष्फलं प्रोक्तं लक्ष्मीर्युध्यति सर्वदा एतत् संकलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेद्य संकलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदय मादो जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जाप्यं संकलीकरणं भवेत् एवं मध्ये द्विवारेण जपेत् संकलितं तुतं लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं तत्त्वजापीदकं कुर्यात् तेतत् संकलितं शुभं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतमं स्तोत्रं प्राप्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः यत्रैतपुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा
लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधिः भृगुर्वारे च रात्रे च पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधिः गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायणः नमोऽस्तु ते नारायणः परं धाम ध्यानं नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तु ते नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायणः नमोऽस्तु ते नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणाद्रिन्दो नारायण नमोऽस्तु ते रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते नारायण उपासस्य गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सेव्यो नारायणः शुद्धो नारायण नमोऽस्तु ते नारायण त्वमेवासि दहराखे हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वद्वाक्याशिरसा गृहीत्वा जपामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय न मे तद्वन्यस्यास्त्रास्ति त्वदन्यन्न हि दैवतं त्वदन्य न हि जानामि पालकं पुण्यवर्धनं यावत् सांसारिको भावो मनस्यो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो पापिनामहमेवाज्ञो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रदे त्वयाहं नैव सृष्टेश्च न स्यात् तत्त्वदयालुता आमयो वा न सृष्टेश्चे दोषधस्य वृथोदयः पापसङ्घपरिश्रान्तः पापात्मा पापरूपघृत त्वदन्यकोऽत्र पापेभ्यस्तात्रास्ति जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव सर्वं मम देव प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यति चेत् तद्विनाकृतं तत्सर्वनिष्फलं प्रोक्तं लक्ष्मीर्युध्यति सर्वदा एतत् संकलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेद्य सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदय मादो जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनर्नारायणं जाप्यं सङ्कलीकरणं भवेत् एवं मध्ये द्विवारेण जपेत् सङ्कलितं तु तं लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं तत्त्वजापीदकं कुर्यात् ते तत्सङ्कलितं शुभं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतमं स्तोत्रं प्राप्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधये सुधिः
यत्रैतपुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधीः भृगुर्वारे च रात्रे च पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायणः नमोऽस्तु ते नारायणः परं धाम ध्यानं नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तु ते नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायणः नमोऽस्तु ते नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणाद्रिन्दो नारायण नमोऽस्तु ते रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते नारायण उपास्यस्य गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सेव्यो नारायणः शुद्धो नारायण नमोऽस्तु ते नारायण त्वमेवासि दहराखे हृदि स्थितः प्रेरकः पेर्यमाणानां त्वया प्रेरितमानसः त्वद्वाक्याशिरसा गृहीत्वा जपामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय न मे तद्वन्यस्यास्त्रास्ति त्वदन्यन्न हि दैवतं त्वदन्य न हि जानामि पालकं पुण्यवर्धनं यावत् सांसारिको भावो मनस्यो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो पापिनामहमेवाज्ञो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रदे त्वयाहं नैव सृष्टेश्च न स्यात् तत्त्वदयालुता आमयो वा न सृष्टेश्चे दोषधस्य वृथोदयः पापसङ्घपरिश्रान्तः पापात्मा पापरूपघृत त्वदन्यकोऽत्र पापेभ्यस्तात्रास्ति जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव सर्वं मम देव प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यति चेत् तद्विना कृतं तत्सर्वनिष्फलं प्रोक्तं लक्ष्मीर्युध्यति सर्वदा एतत् संकलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेद्य सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदय मादौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनर्नारायणं जाप्यं सङ्कलीकरणं भवेत् एवं मध्ये द्विवारेण जपेत् सङ्कलितं तु तं लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं तत्त्वजापीदकं कुर्यात् ते तत्सङ्कलितं शुभं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतमं स्तोत्रं
प्राप्तं ब्रह्मादिकः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधये सुधिः यत्रैतपुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधिः भृगुर्वारे च रात्रे च पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधिः गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायणः नमोऽस्तु ते नारायणः परं धाम ध्यानं नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तु ते नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोऽस्तु ते नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणाद्रिन्दो नारायण नमोऽस्तु ते रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते नारायण उपासस्य गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सेव्यो नारायणः शुद्धो नारायण नमोऽस्तु ते नारायण त्वमेवासि दहराखे हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वद्वाक्याशिरसा गृहीत्वा जपामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय न मे तद्वन्नस्यास्त्रास्ति त्वदन्यन्न हि दैवतं त्वदन्य न हि जानामि पालकं पुण्यवर्धनं यावत् सांसारिको भावो मनस्यो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो पापिनामहमेवाज्ञो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रदे त्वयाहं नैव सृष्टेश्च न स्यात् तत्त्वदयालुता आमयो वा न सृष्टेश्चे दोषधस्य वृथोदयः पापसङ्घपरिश्रान्तः पापात्मा पापरूपघृत त्वदन्यकोऽत्र पापेभ्यस्तात्रास्ति जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव त्वमेव सर्वं मम देव प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यति चेत् तद्विना तत्सर्वनिष्फलं प्रोक्तं लक्ष्मीर्युध्यति सर्वदा एतत् संकलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेद्य संकलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदय मादो जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जाप्यं संकलीकरणं भवेत् एवं मध्ये द्विवारेण जपेत् संकलितं तुतं लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं तत्त्वजापीदकं कुर्यात् ते तत्संकलितं शुभं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत्
गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतमं स्तात्रं प्राप्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत् साधये सुधीः। यत्रैतपुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा। लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधीः। भृगुर्वारे च रात्रे च पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधीः। गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायणः नमोऽस्तुते। नारायणः परं धाम ध्यानं नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तुते। नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायणः नमोऽस्तुते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणाद्रिन्दो नारायण नमोऽस्तुते। रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तुते। नारायण उपास्यस्य गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सेव्यो नारायणः शुद्धो नारायण नमोऽस्तुते। नारायण त्वमेवासि दहराखे हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वद्वाक्या शिरसा गृहीत्वा जपामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय न मे तद्वन्यस्यास्त्रास्ति त्वदन्यन्न हि दैवतं त्वदन्य न हि जानामि पालकं पुण्यवर्धनं यावत् सांसारिको भावो मनस्यो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो पापिनामहमेवाज्ञो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रदे त्वयाहं नैव सृष्टेश्च न स्यात् तत्त्वदयालुता आमयो वा न सृष्टेश्चे दोषधस्य वृथोदयः पापसङ्घपरिश्रान्तः पापात्मा पापरूपघृत त्वदन्यकोऽत्र पापेभ्यस्तात्रास्ति जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव त्वमेव सर्वं मम देव प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यति चेत् तद्विना कृतं तत्सर्वनिष्फलं प्रोक्तं लक्ष्मीर्युध्यति सर्वदा एतत् संकलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेद्य संकलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदय मादो जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनर्नारायणं जाप्यं संकलीकरणं भवेत् एवं मध्ये द्विवारेण जपेत् संकलितं तु तं लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं तत्त्वजापीदकं कुर्यात्
ते तत्सङ्कलितं शुभं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतमं स्तात्रं प्राप्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधये सुधिः यत्रैतपुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधिः भृगुर्वारे च रात्रे च पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधिः गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायणः नमोऽस्तु ते नारायणः परं धाम ध्यानं नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तु ते नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायणः नमोऽस्तु ते नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणाद्रिन्दो नारायण नमोऽस्तु ते रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते नारायण उपासस्य गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सेव्यो नारायणः शुद्धो नारायण नमोऽस्तु ते नारायण त्वमेवासि दहराखे हृदि स्थितः प्रेरकः पेर्यमाणानां त्वया प्रेरितमानसः त्वद्वाक्याशिरसा गृहीत्वा जपामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय न मे तद्वन्यस्यास्त्रास्ति त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं यावत् सांसारिको भावो मनस्यो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो पापिनामहमेवाज्ञो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रदे त्वयाहं नैव सृष्टेश्च न स्यात् तत्त्वदयालुता आमयो वा न सृष्टेश्चे दोषधस्य वृथोदयः पापसङ्घपरिश्रान्तः पापात्मा पापरूपघृत त्वदन्यकोऽत्र पापेभ्यस्तात्रास्ति जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव सर्वं मम देव प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यति चेत् तद्विना कृतं तत्सर्वनिष्फलं प्रोक्तं लक्ष्मीर्युध्यति सर्वदा एतत् सङ्कलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेद्य सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदय मादौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जाप्यं सङ्कलीकरणं भवेत् एवं मध्ये द्विवारेण जपेत् सङ्कलितं तु तं
लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं तत्त्वजापीदकं कुर्यात् ते तत्सङ्कलितं शुभं सर्वान् कामानवाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतमं स्तोत्रं प्राप्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधये सुधिः यत्रैतपुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधिः भृगुर्वारे च रात्रे च पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधिः गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायणः नमोऽस्तुते नारायणः परं धाम ध्यानं नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तुते नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोऽस्तुते नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणाद्रिन्दो नारायण नमोऽस्तुते रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तुते नारायण उपासस्य गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सेव्यो नारायणः शुद्धो नारायण नमोऽस्तुते नारायण त्वमेवासि दहराखे हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वद्वाक्याशिरसा गृहीत्वा जपामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय न मे तद्वन्नस्यास्त्रास्ति त्वदन्यन्न हि दैवतं त्वदन्य न हि जानामि पालकं पुण्यवर्धनं यावत् सांसारिको भावो मनस्यो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो पापिनामहमेवाज्ञो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रदे त्वयाहं नैव सृष्टेश्च न स्यात् तत्त्वदयालुता आमयो वा न सृष्टेश्चे दोषधस्य वृथोदयः पापसङ्घपरिश्रान्तः पापात्मा पापरूपघृत त्वदन्यकोऽत्र पापेभ्यस्तात्रास्ति जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव त्वमेव सर्वं मम देव प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यति चेत् तद्विना तत्सर्वनिष्फलं प्रोक्तं लक्ष्मीर्युध्यति सर्वदा एतत् संकलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेद्य संकलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदय मादो जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः
पुनर्नारायणं जाप्यं सङ्कलीकरणं भवेत्। एवं मध्ये द्विवारेण जपेत् सङ्कलितं तु तं लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं। तत्त्वजापीदकं कुर्यात् तेतत् सङ्कलितं शुभं। सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत्। इति गुह्यतमं स्तोत्रं प्राप्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः। यत्रैतत्पुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं। भूतपैशाच वेताल भयं नैव तु सर्वदा। लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधीः। भृगुर्वारे च रात्रे च पूजयेत् पुस्तकद्वयं। सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधीः। गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः। नारायणः परं ब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो धाता नारायणः परः। नारायणः परो धाता नारायणः नमोऽस्तुते। नारायणः परं धाम ध्यानं नारायणः परः। नारायणः परो धर्मो नारायण नमोऽस्तुते। नारायणः परो वेद्यः विद्या नारायणः परः। विश्वं नारायणः साक्षात् नारायणः नमोऽस्तुते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः। जातो नारायणाद्रिन्दो नारायण नमोऽस्तुते। रविर्नारायणस्तेजः चन्द्रो नारायणो महः। वह्निर्नारायणः साक्षात् नारायण नमोऽस्तुते। नारायण उपास्यस्य गुरुर्नारायणः परः। नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं। सेव्यो नारायणः शुद्धो नारायण नमोऽस्तुते। नारायण त्वमेवासि दहराखे हृदि स्थितः। प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः। त्वद्वाज्ञा शिरसा गृहीत्वा जपामि जनपावनं। नानोपासनमार्गाणां भवकृद्भावबोधकः। भावार्थकृद्भवातीतो भवसौख्यप्रदो मम। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी। त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय। न मे तद्वन्यस्त्रास्ति त्वदन्यन्न हि दैवतं। त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं। यावत् सांसारिको भावो मनस्यो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो। पापिनामहमेवाज्ञो दयालूनां त्वमग्रणीः। दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रदे। त्वयाहं नैव सृष्टेश्च न स्यात् तत्त्वदयालुता। आमयो वा न सृष्टेश्चे दोषधस्य वृथोदयः। पापसङ्घपरिश्रान्तः पापात्मा पापरूपघृत। त्वदन्य कोऽत्र पापेभ्यस्तात्रास्ति जगति तले। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव सर्वं मम देव। प्रार्थनादशकं चैव मूलाष्टकमतः परं। यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं। लक्ष्मीहृदयकं स्तोत्रं यति चेत् तद्विना कृतं तत्सर्वनिष्फलं प्रोक्तं। लक्ष्मीर्युध्यति सर्वदा। एतत् सङ्कलितं स्तोत्रं सर्वकामफलप्रदं। लक्ष्मीहृदयकं चैव तथा नारायणात्मकं। जपेद्य सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदय
मादो जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जाप्यं सङ्कलीकरणं भवेत्। एवं मध्ये द्विवारेण जपेत् सङ्कलितं तु तं लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं तत्त्वजापीदकं कुर्यात् तेतत् सङ्कलितं शुभं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतमं स्तोत्रं प्राप्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत् साधये सुधिः। यत्रैतपुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधिः। भृगुर्वारे च रात्रे च पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधिः। गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायणः नमोऽस्तु ते। नारायणः परं धाम ध्यानं नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तु ते। नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायणः नमोऽस्तु ते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणाद्रिन्दो नारायण नमोऽस्तु ते। रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते। नारायण उपास्यस्य गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सेव्यो नारायणः शुद्धो नारायण नमोऽस्तु ते। नारायण त्वमेवासि दहराखे हृदि स्थितः प्रेरकः पेर्यमाणानां त्वया प्रेरितमानसः त्वद्वाक्याशिरसा गृहीत्वा जपामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय न मे तद्वन्यस्यास्त्रास्ति त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं यावत् सांसारिको भावो मनस्यो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो पापिनामहमेवाज्ञो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रदे त्वयाहं नैव सृष्टेश्च न स्यात् तत्त्वदयालुता आमयो वा न सृष्टेश्चे दोषधस्य वृथोदयः पापसङ्घपरिश्रान्तः पापात्मा पापरूपघृत त्वदन्यकोऽत्र पापेभ्यस्तात्रास्ति जगति तले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव सर्वं मम देव देव। प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यति चेत् तद्विना कृतं तत्सर्वनिष्फलं प्रोक्तं लक्ष्मीर्युध्यति सर्वदा। एतत् सङ्कलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयकं चैव तथा नारायणात्मकं
जपेद्य सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदय मादो जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः। पुनर्नारायणं जाप्यं सङ्कलीकरणं भवेत्। एवं मध्ये द्विवारेण जपेत् सङ्कलितं तु तं लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं। तत्त्वजापीदकं कुर्यात् तेतत् सङ्कलितं शुभं। सर्वान् कामानवाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत्। इति गुह्यतमं स्तोत्रं प्राप्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत् साधये सुधीः। यत्रैतपुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा। लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधीः। भृगुर्वारे च रात्रे च पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधीः। गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायणः नमोऽस्तुते। नारायणः परं धाम ध्यानं नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तुते। नारायणः परो वेद्यः विद्या नारायणः परः विश्वं नारायणः साक्षात् नारायण नमोऽस्तुते। नारायणाद्विधिर्जातो जातो नारायणाद्भवः जातो नारायणाद्रिन्दो नारायण नमोऽस्तुते। रविर्नारायणस्तेजः चन्द्रो नारायणो महः वह्निर्नारायणः साक्षात् नारायण नमोऽस्तुते। नारायण उपासस्य गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सेव्यो नारायणः शुद्धो नारायण नमोऽस्तुते। नारायण त्वमेवासि दहराखे हृदि स्थितः प्रेरकः पेर्यमाणानां त्वया प्रेरितमानसः। त्वद्वाक्या शिरसा गृहीत्वा जपामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्थकृद्भवातीतो भवसौख्यप्रदो मम। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी। त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय न मे तद्वन्यस्यास्त्रास्ति त्वदन्यन्न हि दैवतं त्वदन्य न हि जानामि पालकं पुण्यवर्धनं। यावत् सांसारिको भावो मनस्यो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो। पापिनामहमेवाज्ञो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रदे। त्वयाहं नैव सृष्टेश्च न स्यात् तत्त्वदयालुता आमयो वा न सृष्टेश्चे दोषधस्य वृथोदयः। पापसङ्घपरिश्रान्तः पापात्मा पापरूपघृत त्वदन्यकोऽत्र पापेभ्यस्तात्रास्ति जगति तले। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव सर्वं मम देव देव। प्रार्थनादशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यति चेत् तद्विना कृतं तत्सर्वनिष्फलं प्रोक्तं लक्ष्मीर्युध्यति सर्वदा।
एतत् संकलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेद्य संकलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदय मादो जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जाप्यं संकलीकरणं भवेत् एवं मध्ये द्विवारेण जपेत् संकलितं तुतं लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं तत्त्वजापीदकं कुर्यात् तेतत् संकलितं शुभं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतमं स्तोत्रं प्राप्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधये सुधीः यत्रैतपुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधीः भृगुर्वारे च रात्रे च पूजयेत् पुस्तकद्वयं सर्वथा सर्वदा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः।